ॐ विष्णवे नमः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ श्रीपरमात्मने नमः। अथ श्रीविष्णुसहस्रनामस्तोत्रम्। यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभासत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्त कङ्कमर्चन्त प्राप्नुर्मानवा शुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः शततोत्थितः। तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यांश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेरर्चे नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो वियः पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगच्छये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहौ पुस्त्रेमान् केशवः पुरुषोत्तमः। सर्वः सर्वशिवस्थाणुर्भूताधिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभो शम्भुरादित्य पुष्कराक्षो महास्वनः अनाधिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्त्वष्टस्तविष्टस्तविरो ध्रुवः। अग्रायः शाश्वतः कृष्णो लोहिताक्षप्रतर्दनः प्रभोतस्त्रेककुब्धाम पवित्रं मङ्गलं परम्। ईशानप्राणदप्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वे मेधावे विक्रमः क्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान्। सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्याल प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धः सिद्धिसर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः। वसुर्वसुमना सत्य समात्मा सम्मितः समः। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः। अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः। सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्द्रंष्टश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोने पुनर्वसुः। उपेन्द्रो वामनप्रांशुरमोघः सुचिरोर्जितः। अतेन्द्रियसङ्गरः सर्गो धृतात्मा नियमो यमः। वैद्यो वैद्यः सदा योगी वीरः माधवो मधुः। अतेन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देशपुपुः श्रीमान्नमेयात्मा महादृधृक्। महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः। मरेचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमानस्थिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहा। गुरुरगुरुतमो धाम सत्यसत्यपराक्रमः। निमिषो निमिषस्त्रग्वे वाचस्पतिरुदारधीः। अग्रणिर्ग्रामणि श्रीमान् न्यायो नेता समीरणः। सहस्रमूर्धा विश्वात्मा सहस्राख्यः सहस्रपात्। आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः। अहः संवर्तको वह्निरनिलो धरणीधरः। स्वप्रसादप्रसन्नात्मा विश्वधिग्विश्वभुग्विभुः। सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः। असङ्ख्येयो प्रमेयात्मा विशिष्टः सृष्टिकृच्छुचिः। सिद्धार्थसिद्धिसङ्कल्पः सिद्धिदः सिद्धिसाधनः। वृषाहे वृषभो विष्णुर्वृषपर्वा वृषोदरः। वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः। सुभजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः। नैकरूपो बृहद्रूपः शिपिविष्टप्रकाशनः। ओजस्तेजोत्युतिधरः प्रकाशात्मा प्रतापनः। ऋद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः। अमृतांशोद्भवो भानो शशबिन्दुः सुरेश्वरः। औषधं जगतः सेतो सत्यधर्मपराक्रमः। भूतभव्यभवन्नाथ पवनः पावनो नलः। कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः। युगादिकृद्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजेत्। इष्टो विशिष्टशिष्टेष्टः शिखण्डिनवसो वृषः। क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः। अच्युतः प्रतितः प्राण प्राणदो वासवानुजः। अपां निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः। स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः। वासुदेवो बृहद्भानुरादिदेव पुरन्दरः। अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः। अनुकूलशतावर्ता पद्मे पद्मनिभेक्षणः। पद्मनाभोरविन्दाक्ष पद्मगर्भः शरीरभृत्। महार्धिरद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलः शरभो भीमा समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः। महीधरो महाभागो वेगवानमिताशनः। उद्भवच्छोभणो देवः श्रीगर्भः परमेश्वरः। करणं कारणं कर्ता विकर्ता गहनो गुहः। व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः। परर्धे परमस्पष्ट तुष्टपुष्टसुवेक्षणः। रामो विरामो विरजो मार्गो नेयो नयो नयः। वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः। वैकुण्ठपुरुषप्राण प्राणदः प्रणवपृथुः। हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरुधोच्छिजः। ऋतो सुदर्शनः कालः परमेष्टि परिग्रहः। उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः। विस्तारस्तावरस्थाणुं प्रमाणं बीजमव्ययम्। अर्थोऽनर्थो महाकोशो महाभोगो महाधनः। अनिर्विण्णस्तविष्टोपोर्धर्मयोपो महामखः। नक्षत्रनेमिर्नक्षत्रे छमच्छामः समीहनः। यज्ञैज्यो महेजश्च कृतो सत्रं सतां गतिः। सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम्। सुव्रता सुमुखः सोच्म सुकोशः सुखदस्रुहेत्। मनोहरो जितक्रोधो वीरबाहुर्विदारणः। स्वापनः सवसो व्यापी नैकात्मानेककर्मकृत्। वत्सरो वत्सलो वत्से रत्नगर्भो धनेश्वरः। धर्मगुब्धर्मकृद्धर्मे सदसत्तरमक्षरम्। अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः। गभस्तने मे सत्त्वस्ता सिंहो भूतमहेश्वरः। आदिदेवो महादेवो देवेशो देवभिद्गुरुः। उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः। शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः। सोमपोऽमृतपः सोमा पुरुजित्पुरुषोत्तमः। विनयोजय सत्यसन्धो दासार्हः सात्वतां पतिः। जीवो विनेता साक्षी मुकुन्दो मितविक्रमः। अम्भो निधरनन्तात्मा महोददशयोऽन्तकः। अजो महार्हः स्वाभाव्यो जितामित्रप्रमोदनः। आनन्दो नन्दनो नन्द सत्यधर्मातिविक्रमः। महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः। त्रिपदस्त्रिदशाधक्षो महाशृङ्गः कृतान्तकृत्। महावराहो गोविन्द सुषेण कनकाङ्गदी। गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः। वेधा स्वाङ्गोजितः कृष्णो दृढसङ्कर्षणोच्युतः। वरुणो वारुणो वृक्षा पुष्कराक्षो महामनाः। भगवान् भगः नन्दी वनमाली हलायुधः। आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः। सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः। दिविस्पृक् सर्वदृग्व्यासो वाचस्पतिरयोनिजः। त्रिषामासामगः साम निर्वाणं भेषजं भिषक्। सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम्। शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः। गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः। अनिवर्ते निवृत्तात्मा संक्षेप्ता क्षेमकृत्शिवः। श्रीवत्सवक्ष्या श्रीवासः श्रीपते श्रीमतांवरः। श्रीदः श्रीशः श्रीनिवासः श्रीनिधे श्रीविभावनः। श्रीधरः श्रीकरः श्रेया श्रीमालोकत्रयाश्रयः। स्वक्ष स्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्कीर्तिच्छिन्नसंशयः। उदीर्णा सर्वतक्षक्षोरनीशा शाश्वतस्थिरः। भूषयो भूषणो भूतिर्विशोकः शोकनाशनः। अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः। अनिरुद्धो प्रतिरथः प्रद्युम्नो वितविक्रमः। कालनेमिनिहावीरः सौरिस्सौरजनेश्वरः। त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरिः। कामदेवः कामपाल कामीकातकृतागमः। अनिर्देशपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः। ब्रह्मविद्ब्राह्मणो ब्रह्मे ब्रह्मज्ञो ब्राह्मणप्रियः। महाक्रमो महाकर्मा महातेजा महोरगः। महाक्रतुर्महायज्वा महायज्ञो महाहविः। स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः। पूर्णः पूरयिता पुण्या पुण्यकीर्तिरनामयः। मनोजवस्तिर्थकरो वसुरेता वसुप्रदः। वसुप्रदो वासुदेवो वसुर्वसुमनाहविः। सद्गते सत्कृते सत्ता सद्भूति सत्परायणः। शूरसेनो यदुश्रेष्ठा सन्निवाससुयामुनः। भूतावासो वासुदेव सर्वासु नलयो नलः। दर्पः दर्पतो दृप्तो दुर्धरोऽथा पराजितः। विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्तिः शताननः। एकोऽनेकः स वः ककी यत्तत्पदमनुत्तमम्। लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः। सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी। वीरः विषमः शून्यो घृताशीरश्चलश्चलः। अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक्। सुमेधा मेदजो धन्या सत्यमेधा धराधरः। तेजो वृषो द्युतिधरः सर्वशस्त्रभृताम्बरः। प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः। चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः। चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात्। समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः। दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः। शुभाङ्गो लोकसारङ्गा सुतन्तुस्तन्तुवर्धनः। इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः। उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः। अर्को वाजसनशृङ्गे जयन्तः सर्वविजयी। सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः। महाहृदो महागर्तो महाभूतो महानिधिः। कुमुदः कुन्दरः कुन्दा पर्जन्यः पावनोऽनिलः। अमृतासोऽमृतवपो सर्वज्ञः सर्वतोमुखः। सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः। न्यग्रोधोधुम्बरः शत्वश्चाणूरान्द्रनिषूदनः। सहस्रार्चे सप्तजिह्वा सप्तेधा सप्तवाहनः। अमोरितनघोचिन्तो भयकृद्भयनाशनः। अणुर्बृहत्कृतस्थूलो गुणभिन्निर्गुणो महान्। अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः। भारभृत्कथितो योगी योगीशः सर्वकामदः। आश्रमश्रमणच्छामा सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दम इतादमः। अपराजितः सर्वसहो नियन्ता नियमो यमः। सत्त्ववान् सात्विकः सत्य सत्यधर्मपरायणः। अभिप्रायप्रियार्होर्ह प्रियकीर्तिवर्धनः। विहाय सगतिर्ज्योतिरसुरचिद्हुर्भुग्विभुः। रविर्विरोचनः सूर्यः सवितारविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः। अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः। सनात् सनातनतमः कपिलः कपिरप्ययः। स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरोद्रकुण्डले चक्रे विक्रम्योर्जितशासनः। शब्दातिगः शब्दसः शिशिरः सर्वरीकरः। अक्रूरपेशलो दक्षो दक्षिणाच्छमिणां वरः। विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः। वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरोपोऽनन्तश्रेर्जितमन्युर्भयापः। चतुरस्तो गभीरात्मा विदिशो व्यादिशो दिशः। अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः। जननो जनजन्मादिर्भीमो भीमपराक्रमः। आधारिनलयो धाता पुष्पः स प्रजागरः। ऊर्ध्वगः सत्पथाचार प्राणद प्रणवपणः। प्रमाणं प्राणनिलय प्राणभृत्प्राणजीवनः। तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः। भूर्भुवस्वस्तरुस्तार सविता प्रपितामहः। यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः। यज्ञभृद्यज्ञकृद्यज्ञे यज्ञभुग्यज्ञसाधनः। यज्ञान्तकृद्यज्ञगुह्या मन्नमन्नाद एव च। आत्मयोनिः स्वयं जातो वैखानः सामगायनः। देवके नन्दनः स्रष्टा क्षितीशः पापनाशनः। शङ्खभिन्नन्दकी चक्रे शारङ्धन्वा गदाधरः। रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः। सर्वप्रहरणायुध ॐ नम इति। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं। य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत्। नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः। वेदान्तको ब्राह्मणस्य क्षत्रियो विजयी भवेत्। वैश्यो धनसमुद्रस्याच्छूद्रः सुखमवाप्नुयात्। धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात्। कामानमाप्नुयात् कामे प्रजार्थी प्राप्नुयात् प्रजाम्। भक्तिमानः सदोस्थाय शुचिस्तद्गतमानसः। सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यशः प्राप्नोति विपुलं ज्ञातिप्राधान्यमेव च। अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दते। भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः। रोगार्तो मुच्यते रोगाबद्धो मुच्येत बन्धनात्। भयान्मुच्येत भीतस्थो मुच्येतापन्न आपतः। दुर्गाणितिरत्याशो पुरुषः पुरुषोत्तमम्। स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः। सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानामशुभं विद्यते क्वचित्। जन्म मृत्युजराव्याधि भयं नैवोपजायते। इमं स्तवमधीयान श्रद्धा भक्तिसमन्वितः। युज्येतात्मसुखशान्ति श्रीधृतिस्मृतिकीर्तिभिः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः। भवन्ते कृतपुण्यानां भक्तानां पुरुषोत्तमे। द्योः सचन्द्राकनक्षत्राखन्दिशो भोर्महोदधिः। वासुदेवस्य वीर्येण वृधितानि महात्मनः। ससुरासुरगन्धर्वं छयक्षोरगराक्षसं। जगद्वसे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः। वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमानामाचार प्रथमं परिकल्पते। आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः। जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च। वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः। त्रिलोकान् व्यापभूतात्मा भुङ्क्ते विश्वभुगव्ययः। इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं। पठेद् इच्छे पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभवाप्ययं। भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवन्। न ते यान्ति पराभवम्। ॐ नम इति। ॐ तत्सदिते श्रीमन्महाभारते शतसाहस्रय्यां संहितायां वैयासिक्यामनुशासनपर्वणि श्रीभीष्मयुधिष्ठिरसंवादे श्रीर्विष्णोर्दिव्यसहस्रनामस्तोत्रम्। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्। हरिः ॐ तत्सत्।